ఓం ఆదిత్యాయ నమ అసావాదిత్యో బ్రహ్మ శ్రీ సూర్యనారాయణుడే పరబ్రహ్మము మన వేదోపనిషత్తులు సూర్యభగవంతుని వేన్నోలా ప్రస్తుతించినవి మనకి వేడి వెలుగు గుడ్డ వాన నీరు ప్రసాదించే ప్రత్యక్ష దైవం సూర్యనారాయణుడు ఆరోగ్యం భాస్కరాదిత్య శ్రీ సూర్యనారాయణ స్వామి సర్వజన ప్రాణకోటికి ఆరోగ్యాన్ని తద్వారా ఆనందాన్ని కలగజేస్తున్నాడు నమస్కార ప్రియ సూర్య శ్రీ సూర్య భగవంతుడు నమస్కార ప్రియుడు భక్తులకు కామితాద పతాయకుడు శ్రీరాముడు ధర్మరాజు శాంపుడు శ్రీ సూర్యనారాయణ స్వామిని స్తించి మనోభిశందిని పొందినారు సందోషస్లో సూర్యోపాసన అనిర్వచ్యమైన ఆనందాన్ని భూతం కలిగిస్తుంది ఆజ్యాత్సక్తిని పెంపొందిస్తుంది అగస్త మహర్షి ఉపదేశపొమ్మన ఆదిత్య ఉదయం మహాస్తోత్రం చెప్పి శ్రీరామచంద్రుడు రావణాసిని వందించినాడు గౌరవనీయులు పూజ్యులు శ్రీ హరి అచ్యుత రామశాస్త్రి గారు ఆదిత్య హృదయం మీద శ్లోకాలు అద్భుతంగా చెప్పారు నేను ఎన్నో సంవత్సరాలుగా ఈ శ్లోకాలు వింటున్నాను అలాగే మా భాగవతం గ్రూపుల్లో కూడా మహాభాగవతం గ్రూపులో ఉన్న పిల్లలకు కూడా ఆ గురువుగారైన హరి అచ్యుత రామశాస్త్రి గారు చెప్పిన శ్లోకాలనే వాళ్ళని కూడా ప్రాక్టీస్ చేయాలని ఉద్దేశంతో నేను ఈ వీడియోని యూట్యూబ్లో ఉంచుతున్నాను ఓం ఆదిత్యాయ నమ ततो युद्धपरिश्रान्तम् ततो युद्धपरिश्रान्तम् समरे चिन्तया स्थितमम् समरे चिन्तया स्थितम् रावणम् जाग्रतो दृष्ट्वा रावणम् चाग्रतो दृष्ट्वा युद्धाय समुपस्थितम् युद्धाय समुपस्थितम् दैवतैश्च समागम्य दैव दैत्यसमागम्यम् द्रष्टुमभ्यागतो प्रणमम् द्रष्टुमभ्यागतो प्रणम् उपागम्या उपागम्याब्रवीद्रामम् अगस्त्यो भगवान् ऋषिः अगस्त्यो भगवान् ऋषिः राम राम महाबाहो राम राम महाबाहो शृणु गुह्यम् सनातनम् श्रृणुदुः सनातनम् येन सर्वानरेन्वत्स येन सर्वानरीन्वत्स समरे विजयिष्यसि समरे विजयिष्यसि आदित्यहृदयम् पुण्यम् आदित्यहृदयम् पुण्यम् सर्वशत्रुविनाशनम् सर्वशत्रुविनाशनम् जयावहम् यते नित्यम् यया वहम् यते नित्यम् अक्षयं परमं शिवमम् अक्षयं परमम् शिवम् सर्वमङ्गलमाङ्गण्यम् सर्वमङ्गलमाङ्गल्यम् सर्वपापप्रणाशरम् सर्वपापप्रणाशयम् चिन्ताशोकप्रशमनम् चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् आयुर्वर्धनमुत्तमम् रस्मिमनन्तमम् समुद्ययन्तम् रस्मिमन्तम् समुद्यन्तम् देवासुरनमस्कृतमुरनमस्कृतम् देवा पूजयस्व वि वस्वनुत्तमम् पूजयस्व वि वस्वन्तम् भास्करम्भुवनेश्वरम् भास्करम्भुवनेश्वरम् सर्वदेवात्मकोख्येषः सर्वदेवात्मकोह्येशः तेजस्वी रश्मिभावनः तेजस्वी रश्मिभावनः भावनः एष देवासुरगनान् एष देवासुरगनान् श्लोकान् पादिजभस्तिभिः श्लोकान् पादिजभस्तिभिः एष ब्रह्मा च विष्णुश्च एष ब्रह्मा च विष्णुश्च शिवः कन्दत प्रजापतिः शिवः कन्दत प्रजापतिः महेन्द्रोधनदकालः महेन्द्रोधनदकालः यमः सोमोक्ष्यम्पतिः यम सोमोक्ष्यम्पतिः पितरो वसवः पितरो वसवसाक्षाः शस्विनौ मरुतो मनुः शश्विनौ मरुतो मनुः वायुर्वनुप्रजाप्राणाः वायुर्वन्निष्प्रजाप्राणाः ऋतुकर्ता प्रजापतिः ऋतुकर्ता प्रजापतिः आदित्यः सविता सूर्यः आदित्यः सविता सूर्यः खगः पूषागभसि खगः पूषागभसि मान् सुवर्णसदृशोभानुः कुला नता सुवहा न हो स्वर्ण रेता दिवाकरह स्वर्ण रेता दिवाकरह हरिदश्वस्त सहस्त्रक्षिहि हरिदश्वस्त सहस्त्रक्षिहि सप्त सप्तिम मरीचिमान सप्त सप्तिम मरीचिमान तिमिरोन् मथनस्यं हुहु

ः अग्निगर्भो जितेष पुत्रः अग्निगर्भो पुत्रः शङ्खः शिशिरनाशनः शङ्खः शिशिरनाशनः व्योमनाथ स्वमोभेरि व्योमनाथ स्वमोभेरि रुग्रजुस्सामपारगः घनवृष्टिरपामित्रः घनवृष्टिरपामित्रः विन्ध्यवीही प्लवमङ्गमः विन्ध्यवि आतपी मण्डले मृत्युः <Sýstếng> आगती मण्डली मृत्युः <दुच्च्यू>। पिङ्गलः <Sýst> <चीजला> सर्वतापनः <पनाहा>। पिङ्गलः <Sýst> सर्वतापनः कविर्विश्वो महातेजाः कविर्विश्वो महातेजाः <Sýst> <Sýst> रक्त <रक्तस्ता> सर्वभवोत्सवः <Sýst> <वाहा>। रक्त सर्वभवोत्सवः <Sýst> नक्षत्रिविग्रहताराणाम् नक्षत्रग्रवतानाम् अधिपो विश्वभावनः अधिपो विश्वभावनः तेजसामपि तेजस्वी तेजसामपि तेजस्वी द्वादशाश्वन्नमोऽस्तु ते द्वादशात्वन्नमोऽस्तुते नमः पूर्वाय गिरये नमपूर्वाय गिरये पश्चिमे गिरये नमः पश्चिमे गिरये नमः ज्योतिर्गणानाम् पतये ज्योतिर्गणानाम् दिनाधिपत नम दिनापत नम जयाय जय भद्राय जयाय जय भद्रा हरश्वाय नमो नम हवाय नमो नम नमो नम सहस्राशो नमो नम सहस्राशो आदि नमो नम दित्राय नमो नमः नम भुग्राय वीराय नम भुद्राय वीराय सारङ्गाय नमो नमः सारङ्गाय नमो नमः नम, नम पद्मप्रबोधाय नमः पद्मप्रबोधाय माताण्डाय नमो नमः माताण्डाय नमो नमः ब्रह्मेशाना

सूरिया वर्चे सूर्यादिवचे भास्वते सर्वक्षा भास्वतेभक्षा रौद्रा वपुषे नम रौद्रा बपुषे नम तमोघ्नाय हिमघ्नाय तमोघ्नाय शत्रुघ्नाया शत्रुघ्ना कृतघ्नघ्नाय देवाय कृतघ्नाय देवाय ज्योतिषाम् पतये नमः ज्योतिषाम् पतये नमः तप्तचामीकराभाय तप्तचामीकराभाय वह्नये विश्वकर्मणि वह्नये विश्वकर्मणि नमः समोऽभिलिघ्नाय रुचये लोकसाक्षिणे रुचये लोकसाक्षिणे नाशयचेष वैभूतम् नाशयत्येष वैभूतम् तथैव सुजति प्रभुः तथैव सुजति प्रभुः पायचेषतपत्येषः पायचेष तपत्येषः वर्षत्येषक्तिभिः वर्षत्येष जक्तिभिः येष सुप्तेषु जागर्ति येष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रम् च एष चैवाग्निहोत्रम् च फलम् शैवाग्निहोत्रिणाम् फलम् चैवाग्निहोत्रिणा वेदाश्चक्रतवस्यैव वेदाश्चक्रतवस्यैव क्रतूणाम् फलमेव च त्रतूनाम् फलमेव च यानि कृत्यानि लोकेषु यानि कृत्यानि लोकेषु सर्वयेषरविप्रभुः सर्वयेशरविप्रभुः येन मापत्सु पृच्छ्रेषु येन मापत्सु पृच्छेषु कान्तारेषु भयेषु च कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चित् कीर्तयन् पुरुषः कश्चित् नावसीदति वाघवा नावसीदति वाघवा पूजयस्वै नेताग्रः पूजयस्वै नेताग्रः देवदेवम् जगत्पतिम् जगत्पतिम् एतत् त्रिगुणितम् जत्वा एतत् त्रिगुणितम् जत्वा युद्धेषु विजयिष्यसि युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो अस्मिन् क्षणे महाबाहो रावणम् त्वम् वधिष्यसि रामयम्बुम् वधिष्यति एवमुक्त्वा ताटश्यः एव मुक्त्वा तदाकस्य जगामच यथागतम् जगामजयथागतम् एतत् श्रुत्वा महातेजाः एतत् श्रुत्वा महातेजाः नष्टशोको भवत्तदा नष्टशोको भवत्तदा धारयामास सुप्रीतः धारयामास सुप्रीतः राघवम प्रयतात्मवान् राघवम प्रयतात्मवान् आदित्यम् प्रेक्ष्य त्यक्त्वा तु आदित्यम् प्रेक्ष्य त्यक्त्वा तु परम् हर्षमवाप्तवान् परम् हर्षमवाप्तवान् त्रिराचयं यसु चिर्भूत्वा त्रिराचम्यसु वीर्यवान, धनुरादाय वीर्यवान् धनुरादाय वीर्यवान् रावणम् प्रेक्ष्य हृष्टात्मा रावणम् प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् युद्धायसमुपागमत् सर्वयत्नेन महता सर्वयत्नेन महता वधे वधेतस्य धृतोऽभवत् वधे तस्य घृतो भवत् अथ रविरवदम् निरीक्ष्य रामम् अथ निरीक्ष्य रामम् मुदितमनाः परमम् प्रहुष्यमाणः मुदितमनाः परमम् प्रहुष्यमाणः निशिचरपति विदित्वा निशिचरपति विदित्वा सुरगणमध्यगतो वचस्वरेति सुरगणमध्यगतो वचस्वरेति